प्रधाननिवेदनम् आचमनीयं समर्पयामि। ॐ योवां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावा अवां पुष्पान् पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योवामायतनं वेद आयतनवान् भवति। वेदोक्त स्वर्णपुष्पं समर्पयामि। या देवी सर्वभूतेषु विष्णुमायेति संसिता ॐ नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संसिता ॐ नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संसिता ॐ नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संसिता ॐ नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संसिता ॐ नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु ललितारूपेण संसिता ॐ नमस्तस्यै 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 नमो नमः। विद्यावन्तं शश्वन्तं लक्ष्मीवन्तं च मां गुरु रूपं तेरयं देवी यशो देवी शोनिः। ॐ राजाधिराजाय हृदयसाहिने नमो वयं श्रवणाय कुर्महे समे कामान् रामरामाय मह्यं कामेश्वरो वैश्रवणो ददात् कुबेराय वैश्रवणाय महाराजाय नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते बणे विभ्राजिनो देवी दुर्गे देवी नमोऽस्तुते। सर्वबाधाप्रशमनं त्रैलोक्यसागरेश्वरि एवमेव त्याकार्यम् अस्मद्वैरिविनाशनम्। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय वराय वरपुरुषाय परमात्मने परकर्म मन्त्र यन्त्र तन्त्र औषध अस्त्र साणि अंगर भंगर वृत्तयोर्मोदय मोदय। ॐ नमो भगवते महासुदर्शनाय वीभ्रे ज्वालावरिदाय सर्वशिक्षोभनगराय कुम्भब्रह्मणे परञ्ज्योतिरे सहस्राय हुम्भट् स्वाहा। ॐ श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामाय नमो नमः। ॐ श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामाय नमो नमः। ॐ श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामाय नमो नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द हर हर नमः பார்வதீபதையே। வேல் முருகனுக்கு, வீரவேல் முருகனுக்கு, ஞானவேல் முருகனுக்கு. கலையாத கல்வியும் குறையாத வயதும் ஓர் கவடு வாராத நட்பும் கன்றாத.